का। छत्तीसगढ़ राज्ये 20 विधानसभासनेषु मतदानमद्य पूर्वमुख्यमन्त्रिणं रमणसिंहं कांग्रेस प्रदेशाध्यक्षं दीपक बैज इत्येतं च समेत्य अनेक शीर्षस्तरीयनेतॄणां भविष्यमद्य लग्नमतदानम्। मिजोरम राज्यस्य सर्वेषु 40 विधानसभासनेषु अपि मतदानमद्य 74,100 प्रत्याशिनां तत्र भाग्यमस्ति परीक्ष्यमाणम्। शासनारूढं मिजो नेशनल फ्रंट इति दलं, जोरम पीपल्स मूवमेंट इत्येतत् दलम् अथ कांग्रेस दलम् अत्र निर्वाचने विशेषतः स्पर्धन्ते। प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्यत्रये कुर्यात् निर्वाचनपराः जनसभाः। छत्तीसगढ़ राज्यस्य विश्रामपुरे, मध्यप्रदेशस्य सीधीस्थले, तेलंगाना राज्यस्य च हैदराबाद नगरे कुर्यात् प्रधानमन्त्री जनसभाः। अपरत्र राजस्थाने भाजपा दलार्थम् अमित शाह कुर्यात् प्रचारम्। अन्यदलीयैः अपि क्रियते महीयान् प्रचारः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृते उत्तराखण्ड प्रवासे। गोविंद वल्लभ पंत कृषि प्रविधि विश्वविद्यालयस्य 35 दीक्षान्त समारोहे स्यादसौ सम्मिलिता। अथ क्रिकेट क्रीडायाः विश्वचषक प्रतियोगितायाम् अद्य मुम्बईनगरे अफगानिस्तानदलं स्यात् ऑस्ट्रेलियादलसम्मुखम्। अफगानिस्तानदलं तावत् स्पर्धामेतां विजित्य उपान्त्यचक्रे स्वसंप्रवेशाय स्यात् दत्तचित्तं क्रियमाणप्रयत्नमपि। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। छत्तीसगढ़ विधानसभा निर्वाचनस्य प्रथमचरणपरं मतदानम् अद्य जायमानमस्ति। एतस्मिन् निर्वाचनात्मके प्रथमचरणे 11 जनपदानां 20 विधानसभा क्षेत्रेषु मतदानम् अनुष्ठीयमानमस्ति। एतस्मिन् चरणे अद्य 8,70,000 लक्षाधिकाः मतदातारः 23,200 प्रत्याशिनां, यत्र 25 संख्याकाः महिला प्रत्याशिन्यः तासामपि राजनीतिपरं भाग्यं निर्णेतुं सन्नद्धाः सन्ति। मोहला, मानपुर, अंतागढ़, भानुप्रतापपुर, कांकेर, केशकाल, कोंडागांव, नारायणपुर, दंतेवाड़ा, बीजापुर, कोंटा इत्येतेषु स्थलेषु मतदानं प्रातः 7 एव आरब्धमस्ति, यत्र द्विप्रहरस्य 3 यावत् मतदानमेतत् अनुष्ठितं स्यात्। अथ अन्येषु 10 स्थलेषु नाम खैरागढ़, डोंगरगढ़, राजनांदगांव, डोंगरगांव, खुज्जी, पंडरिया, कवर्धा, बस्तर, जगदलपुर, चित्रकोट इत्यत्र च प्रातः 8 सायं 5 यावत् मतदानप्रक्रिया अद्यतनी अनुष्ठिता भवेत्। निर्वाचनायोगेन तावत् शान्तिसमन्वितमतदानं सुनिश्चेतुं व्यापकरीत्या सुरक्षाव्यवस्थायाः प्रबन्धः कृतः अस्ति। मिजोरम राज्ये विधानसभा निर्वाचनाय मतदानम् अद्य समारब्धमस्ति। मिजोरम विधानसभायाम् आहत्य 40 विधानसभासनानि सन्ति। तत्र प्रायः 8.5 लक्षाधिकाः मतदातारः आहत्य 74,100 प्रत्याशिनां भाग्यं निर्धारयिष्यन्ति। मिजोरम राज्ये ऐषमः निर्वाचने प्रत्याशिषु 18 संख्याकाः महिलाः प्रत्याशित्वेन सन्ति। तत्रैव 55,100 संख्याकाः पुरुषप्रत्याशिनः सन्ति। मिजो नेशनल फ्रंट इति दलस्य, कांग्रेस दलस्य, जोरम पीपल्स मूवमेंट दलस्य चापि सर्वासु 40 आसनेषु प्रत्याशिनः सन्ति। तत्रैव भाजपा दलस्य प्रत्याशिनः 23 आसनेषु निर्वाचनसङ्गरे प्रत्याशिरूपेण सहभागितां कुर्वन्ति। छत्तीसगढ़ राज्यस्य सर्वे अपि प्रसिद्धाः प्रचारकाः अनवरतं युद्धस्तरे प्रचारकर्मरताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य 3 राज्येषु नैर्वाचनिकसभाः कुर्यात्। सर्वप्रथमं प्रधानमन्त्री छत्तीसगढ़ राज्यस्य विश्रामपुरे प्रातः 11 जनसभां सम्बोधयेत्। द्वितीयचरणाय नवम्बर मासस्य 17 दिनाङ्के 70 आसनेभ्यः मतदानं भविष्यति। मतगणना च डिसेम्बर मासिके 3 दिनाङ्के
भविष्यति। अनन्तरं प्रधानमन्त्री मध्यप्रदेशस्य सीधी-जनपदे अथ च हैदराबाद इत्यत्रापि एकां जनसभां सम्बोधयेत्। अवधातव्यमस्ति यत् तेलङ्गानाराज्ये एकस्मिन्नेव चरणे नवम्बर् मासस्य 30 दिनाङ्के मतदातारः स्वमताधिकारस्य प्रयोगं करिष्यन्ति इति। राजस्थानराज्ये अपि विधानसभा निर्वाचनाय प्रचाराभियानं तीव्रीभूतमस्ति। केन्द्रीयगृहमन्त्री अमितशाहः अद्य राजस्थानस्य 3 विधानसभाक्षेत्रेषु नैर्वाचनिकप्रचारयात्राः कुर्यात्। कुचमन, मकराना, परबतसर इत्येतेषु विधानसभाक्षेत्रेषु अमितशाहः नैर्वाचनिकप्रचारसभाः अपि सम्बोधयेत्। स्थानत्रये अपि पूर्वं जनसभाः अनन्तरं च रथसभाः आयोक्ष्यन्ते। राजस्थानराज्यस्य सर्वेषु 200 विधानसभासनेषु मतदानं नवम्बर् मासस्य 25 दिने भविष्यति। अथ मतगणना च तत्र डिसेम्बर् मासिके 3 दिनाङ्के अनुष्ठास्यते। भारतयात्रां प्रति आगतः भूटाननरेशः जिग्मे खेसर नामग्याल वांगचुक इत्येषः प्रधानमन्त्रिणं नरेन्द्रमोदिनं ह्यः मिलितवान्। भूटाननरेशः प्रधानमन्त्री मोदी च द्विपक्षगतसहयोगस्य सम्पूर्णायामानां विषये पारस्परिकहितसम्बद्धानां क्षेत्रीयवैश्विकप्रकरणेषु च चर्चितवन्तौ। ध्यातव्यमस्ति यत् भूटाननरेशः जिग्मे खेसर नामग्याल वांगचुक इत्येषः नवम्बर् मासस्य 3 दिनाङ्कतः आरब्धे 8 दिवसीय स्वभारतयात्रावधौ अस्ति। प्रधानमन्त्री नरेन्द्र मोदी भूटाननरेशं सम्मिल्य तत्र एक्स इत्याख्ये सामाजिकान्तर्जालपटले लिखितवान् यत् भूटानस्य महामहिमान्वितनरेशस्य जिग्मे खेसर नामग्याल वांगचुक इत्यस्य भारते स्वागतं कुर्वन्नहं प्रसीदामि। अद्वितीयानाम् अनुकरणीयानां च भारत-भूटान-सम्बन्धगत विभिन्नपक्षाणाम् अनुषङ्गेण आवयोः मध्ये घनिष्ठतया स्पष्टतया च चर्चा समनुष्ठिता। भूटानस्य मैत्रीपूर्णान्वितानां जनानां विकासार्थं कल्याणार्थं च महामहिम्नः दृष्टिकोणगतं माहात्म्यम् अहं गम्भीरतया अवगच्छामि। प्रधानमन्त्री नरेन्द्र मोदी ईरानदेशस्य राष्ट्रपतिना डॉक्टर सैयद इब्राहिम रायसी इत्येतेन सह दूरभाषेण संवादं साधितवान्। उभाभ्यां नेतृभ्यां पश्चिमैशिया क्षेत्रगतसङ्घर्षस्थितिम् आलक्ष्य अथ इस्रायेल-हमास संघर्षविषयं च आधृत्य विचाराणाम् आदानप्रदानं जातम्। प्रधानमन्त्रिणा आतङ्कवादाश्रितासु घटनासु हिंसाप्रपीडितनागरिकजीवनदुःस्थितिषु च गभीरा चिन्ता प्रकटिता। तेन इस्रायेल पैलेस्टीन प्रकरणे भारतस्य दीर्घकालिकी सुसंगता स्थितिः च पुनरपि स्पष्टीकृता। नेतृद्वयेनैव तावत् संघर्षस्थितेः अपाकरणाय निरन्तरं मानवविषयसाहाय्याय शान्तिसौस्थैर्यसम्पादनार्थं च अपेक्षितपदक्षेपविषये बलं प्रदत्तम्। एतान् विषयान् समेत्य उभाभ्यामपि नेतृभ्यां बह्वायामि द्विपक्षगतसहयोगविषये अपि साम्प्रतिकी प्रगतिः समीक्षिता। द्वाभ्यामेव क्षेत्रगतसम्पर्कपरिष्करणाय ईरानदेशस्थेः चाबहार जलपोताश्रयस्थले अवधानार्थम् एतस्मिन् विषये च प्राथमिकतां प्रदातुमपि स्वपक्षः उपस्थापितः। उपराष्ट्रपतिः जगदीप धनखडः स्वकीये एकदिवसीययात्रावधौ मुम्बईस्थितस्य भारतीय प्रौद्योगिकी संस्थानस्य छात्रान् संकायसदस्यान् च सम्मिलितवान् अथ तान् तत्र कार्यक्रमे सम्बोधितवान् अपि। Very strong, and the nation is safe in your hands, and I have no doubt you will take the nation, Bharat 2047, gloriously as a developed nation of the world. IIT Bombay alumni have made remarkable contributions in the progress of the nation. There are many, however, illustratively, the list is very long. One cannot be exhaustive. They are impacting every part of the globe. वित्तमन्त्रालयेन वाणिज्योद्योगमन्त्रालयेन श्रमवृत्तिमन्त्रालयेन सह मिलित्वा दृढ सतत संतुलित समावेश विकासः इत्यस्मिन् विषये एकस्याः संगोष्ठ्याः आयोजनं कृतम्। वित्तमन्त्रिपदासीना निर्मला सीतारामणवर्या उक्तवती यत् विकासः दृढः, स्थायी, सन्तुलितः, समावेशी च स्यात्। एतदर्थं वैश्विकस्तरे गृहस्तरे च प्रयासाः अपेक्ष्यन्ते। तत्र गोष्ठ्यां विकासाय, व्यापारवृद्ध्यै, भविष्यसज्जताभ्यः, वित्तीयसमावेशसंवर्धनाय च विविधसत्रेषु चर्चाः जाताः।
केन्द्रीयः शिक्षा कौशल विकास मंत्री धर्मेन्द्र प्रधानः अथ च ऑस्ट्रेलिया देशस्य शिक्षामन्त्री सांसदः च जेसन क्लेयर इत्यसौ गुजरातराज्यस्य गान्धीनगरे द्विपक्षीयोपवेशनं कृतवन्तौ। देशयोः मिथः शैक्षणिकानुसन्धानकौशलसहयोगादीनां संवर्धनाय पञ्चसहमतिज्ञापनपत्राणि विनिमयीकृतानि। उभाभ्यां मन्त्रिभ्यां शिक्षाकौशलक्षेत्रे द्विपक्षीयसहयोगपरा व्यापकसमीक्षा कृता अथ च देशयोः मिथः जनानां गतिशीलितां वृत्तिसम्बद्धयोग्यतां समृद्धज्ञानाश्रयिताम् अथ कौशलसहभागिताम् आलक्ष्य दृढीकरणपरा परस्परं सहमतिः अभिव्यक्ता। प्रशासनेन विद्युत् क्षेत्रीयेषु समाह्वानविषयेषु विचाराय विमर्शाय च राज्यानां केन्द्रशासितप्रदेशानां च विद्युत् नवीकरणीयोर्जामन्त्रीणां द्विदिवसीयं राष्ट्रियसम्मेलनम् आयोज्यते। नवम्बर् मासस्य 6-7 च दिनाङ्कयोः नवदिल्ल्याः भारतमण्डपम् इत्यत्र आयोज्यमाने एतस्मिन् सम्मेलने उद्घाटनसत्रं सम्बोधयन् केन्द्रीयविद्युत्मन्त्री आर्.के. सिंहः देशे वर्धमानविद्युदापूर्तये क्रियमाणान् पदक्षेपान् अथ तत्सम्बद्धान् स्वविचारान् उपस्थापितवान्। सः उक्तवान् यत् भारतीयार्थव्यवस्थायाः वृद्धेः सङ्केताः दृश्यन्ते। अनन्तरं पत्रकारवार्तायामपि सः उक्तवान् यत् अद्यत्वे ग्रामीणक्षेत्रेषु विद्युतः उपलब्धता प्रायः 22 होराः यावत् संवृत्ता। सहैव देशस्य ऊर्जाक्षमता अपि पूर्वापेक्षया अभिवृद्धा अस्ति इति। प्रधानमन्त्रिणा नरेन्द्रमोदिना लिखिते माडी इति गरबा-गीते शरत्पूर्णिमायाः रात्रौ गुजरातराज्यस्य राजकोटनगरे 1,00,000 जनाः युगपद् गरबा-नृत्यं कृत्वा विश्वकीर्तिमानं रचितवन्तः। राजकोटनगरस्य रेस्कोर्स् ग्राउण्ड् इत्यस्मिन् प्राङ्गणे लक्षाधिकाः जनाः गरबा इत्यस्मै विशेषनृत्याय एकत्रिताः आसन्। वर्ल्ड रेकॉर्ड ऑफ इंडिया इत्यस्य दलस्य उपस्थित्यां गायकेन पार्थिव गोहिल इत्यनेन प्रधानमन्त्रिणा मोदिना लिखिता गरबा-गीतिः गीता, यत्र 1,00,000 जनाः गरबा-गीते सहैव नृत्यं कृतवन्तः। गुजरातराज्यस्य गृहमन्त्री हर्ष संघवीः अथ च प्रदेशस्य भाजपादलाध्यक्षः CR पाटिलः तेषां 1,00,000 जनानाम् उपस्थित्यां विश्वकीर्तिमानस्य सम्बद्धं प्रमाणपत्रं स्वीकृतवन्तौ। मेरा नाम जानवी मोया है और मैं गुजरात राजकोट की रहने वाली हूँ। अभी मैं राजकोट रेसकोर्स में हूँ जहाँ पे वर्ल्ड रिकॉर्ड बना है। उसमें माड़ी गरबा में हमने किया है जो प्रधानमंत्री ने लिखा हुआ है। क्रिकेट क्रीडायाः विश्वचषकप्रतियोगितायाम् अद्य मुम्बईनगरे अफगानिस्तानदलम् ऑस्ट्रेलियादलसम्मुखं स्यात्। अफगानिस्तानदलं तावत् स्पर्धाम् एतां विजित्य उपान्त्यचक्रे स्वसम्प्रवेशाय दत्तचित्तं क्रियमाणप्रयत्नमपि भवेत्। अपरत्र ऑस्ट्रेलियादलम् अन्तिमचतुष्के स्वस्थानं दृढं कर्तुं स्पर्धाम् एतां महता अन्तरेण विजेतुं स्वसामर्थ्यं प्रदर्शयेत्। अन्ताराष्ट्रीय क्रिकेट परिषदः एकदिवसीय विश्वचषकप्रतियोगितायां ह्यः बाङ्ग्लादेशदलं श्रीलङ्कादलविरुद्धं विजयम् अवाप्नोत्। तावत् दलद्वयमेव प्रतियोगितायाः एतस्याः उपान्त्यचक्रप्रवेशार्थं सम्पूर्णतः बहिर्भूतमेव। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।